अन्दरकी नमस्कारं श्रीगणनायकाष्टं एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनम् बालेन्दु सकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमाला विभूषितं कामरूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठम् कर्णचामरभूषितं पासाङ्कुशधरं देवं वन्देऽहं गणनायकम् देवासुरमहाहवे योद्धुकामं महावीरं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्वसिद्धविद्याधरै सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्रीगणनायकाष्टकं सम्पू